अनायकै गदायकम् विनाशिदे भगैत्यगम् नदाशुभाशुनाशकम् सभामितम् विनायघम् ने नरादिबीगम् नवोर्यवाश्वरम् धमस्सुराजम् गतादिकागदुत्तरम् गुहेश्वरम् नितीश्वरम् गजेश्वरम् गणेश्वर महेश्वरम् धमासे भरातरम् निरन्तरम् समस्तलोदशङ्करम् निरक्तजै च कुञ्जरम् धरेधरो वरम्बरम् भरे भवत्रमक्षरम् धृमागरम् शमागरम् मुगागरम् यशस्करम् भनस्कृदाम् नमस्कृदाम् नमस्करो विवाश्वरम् अजिषनातिमाथनम् जिरञ्जनो गिवाजनम् पुरारिपूर्वनन्दनम् सुरारिगर्वसर्वनम् प्रभञ्जनासभीषणम् धनञ्जजाभिभूषणम् घोलथाघबारणम् हे पुराणबाहनम् निदान्तकान्तदन्तकान्तमन्तकान्तकात्तजम् अचिन्त्यरूपमन्तगीरमन्तराजगृन्तकम् रतन्तवे निरन्तरम् वसन्तमेव योगिनाम् धमेव तम् धमेव तम् विचिन्तया महागणेश महागणेशपञ्जरत्नमादजे नजोन्नगम् प्रजल्पजे प्रवागजे श्वरम् गणेश्वरम् अरोघदा मदोहदा शुशाकेदा शोभद्रदाष्टबोधिमप्युभै वेशोषि महागणपतिरे नमः इन्द्रीकर्तनै याने भर्तने पौलुङ्गयित्रणै नन्दीमरन्दने यानकुलिञ्जि बुन्दिजल् वैतरणे पोतृकिन्धेने वाक्कुण्ठानि लवणमुण्डा मामढरा नूकुण्डा மேனி இரங்காது கொண்டிருப்பார் திருமேனி வெந்திடால் பாதம் தப்பா மரசார்வார்சமக் கேனபதி என்றிலே கலங்குμβல்வினை கணபதி என்றிலே ஞானனும் காலனும் கேதலம் கணபதி என்றிலே கருஹம் ஆதலார் கணபதி என்றிலே கவளைகள் தீருமே தைதாம்பே சுகம் மஹா கணபதியே நமஹ

मङ्गलः बाले गुरोजिनामसंवत्सरे सालीभाषणे कलियुधादि उत्तराजने वसन्तऋतो ऋषभमासे संयुक्ताय पूर्वाशा नक्षत्रादेतौनुवासरसंविक्तायाम् शुभदितो शुभनक्षत्रे शुभरासो एवम् गुणे सकले विशेषेन वसिष्ठाय अखिलाण्डकोटि ब्रह्माण्डनाय मुशीगा रूहे ना हर भाषां गुणस्त्रया श्री बलम्बुरी

जेकार क्षत्रे वृचि रासो दादस्य राजा हरिपुत्रामि नामधेयस्य जस्य धर्मभक्तिना okay. देवतिने क्षत्रे वीरा रासो दादस्य राजा सेनपुत्रि नामधेयस्य जस्य हा सजमानस्य okay. हा अष्टादश क्षत्रे कन्या रासो दादस्य राजा हरिविन्द्र नामधेयस्य जस्य हा धर्मभक्तिना विशाखा नक्षत्रे तुला रासो प्रियदर्शनी नामधेयस्य कुमारस्य रेवती नक्षत्रे मीना रासो देवपादा नामधेयस्य हसिजमानस्यः उत्तरा नक्षत्रे कन्या रासो प्रभावती नामधेयस्यः चराब्रूंभानां श्रेष्ठे विगे विसेजे दीर्घे आयुः आरोग्ये ऐश्व्या मनोरले अविष्ट सिद्ध्यम इका सिद्ध्यम सत्सध सौभाग्ये शुभबलभा सिद्ध्यं धने घरे वस्तुभागे भूषणादी अभीव्य विवशाजे यव मारे उपयोग रीतिना दिने दिने कोटी कोटी दशो व्यछे लाभगंधादि सिद्ध तत् आरुध्य नाम नवानम नवविदानम दुर्गा नाम रविता नाम अनुकूल यदा सिद्ध तत् सूर्य सन्द्रं अंगारके बुध बृहस्पति शुक्र आदित्य देव तव कृते त्रिदोषे त्रिदोषोस्ते भले देवता हरिपुरने कृपा गदां छे सिद्धेत्तम हक्कलक्ष्मी नित्यभासे कृपा गदां छे सिद्धेत्तम अस्य क्षमानक्ष्याः मूलप्रेदे विशासे ब्रह्माराजजा यमदूते दाघिनी दाघिनी सम्भिनी भोगिनी वसन्घरी विखारी दुर्देवते उपद्रव निवारणा सिद्धेत्तम विजेरथः अश्वत्थामा परशुरामा महाबली महाबलीचक्रवर्ती जाजे निभीषण मार्कण्ठेजे सप्त चिरञ्जीविदेवता कृपाकदार्थे सिद्ध्यम् श्रीवदम्बुरी सूलविनायकस्वामिनः अनुगृहे वरप्रसादसुतीर्थम् समस्त मंगल कार्य अनुकूल प्राप्त सिद्धम विशेषतः ऋषभ मासे शंकर कर चतुर्थी विशेष पूजा आरंभ काले पूर्वांग विज्ञेश्वरे शुद्धि पुण्या हवादन पूजा अद्य अच्छा दृश्य अक्षधान क्रदो निधाया अब उपस्थस्या शुद्धि पुण्या हवादन जब घर में सर्वे भ्यो ब्रह्मणे भ्यो नमः